ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 10 श्लोक 9। वेदान् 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 पुराणनिवहान् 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 वेदान् पुराणनिवहान् वेदान् पुराणनिवहान् वेदान् पुराणनिवहान् अपि सर्वविद्याः अपि सर्वविद्याः अपि सर्वविद्याः वेदान् पुराणनिवहानपि सर्वविद्याः वेदान् पुराणनिवहानपि सर्वविद्याः वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् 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 निज आननगणात् निज आननगणात् निज आननगणात् निजाननगणात् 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 चतुः आनन असौ चतुः आनन असौ चतुः आनन असौ चतुराननोऽसौ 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 कुर्वन् निजाननगणात् चतुराननोऽसौ कुर्वन् निजाननगणात् चतुराननोऽसौ कुर्वन् निजाननगणात् चतुराननोऽसौ वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगणात् चतुराननोऽसौ वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगणात् चतुराननोऽसौ वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगणात् चतुराननोऽसौ पुत्रेषु तेषु पुत्रेषु तेषु पुत्रेषु तेषु विनिधाय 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 पुत्रेषु तेषु विनिधाय पुत्रेषु तेषु विनिधाय पुत्रेषु तेषु विनिधाय ससर्गवृद्धिं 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 पुत्रेषु तेषु विनिधाय ससर्गवृद्धिं पुत्रेषु तेषु विनिधाय ससर्गवृद्धिं पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवन् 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 तव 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 अप्रानुवंस्तव अप्रानुवंस्तव अप्राप्नुवंस्तव पदाम्बुजम् आश्रितः अभूत् पदाम्बुजम् आश्रितः अभूत् पदाम्बुजम् आश्रितः अभूत् पदाम्बुजमाश्रितोऽभूत् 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 अप्रानुवंस्तव पदाम्बुजमाश्रितोऽभूत् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् अप्रानुवंस्तव पदाम्बुजमाश्रितोऽभूत् पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगणात् चतुराननोऽसौ वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगणात् चतुराननोऽसौ वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगणात् चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् वेदान् पुराणनिवहानपि सर्वविद्याः
कुर्वन्निजाननगणाच्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाच्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाच्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाच्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाच्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाच्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत्